अथ द्वितीयोऽध्यायः उत्तरनारायणसूक्तं पुरुषसूक्तं वा हरिः ॐ ॐ सहस्रशिरेखाबुरुघः सहस्राक्षः सहस्रपात स भूमिगुं सर्वदस्मृत्वात्यतिष्ठद्दशाङ्गुलम् ॐ भूरुघ एवेदगुं सर्वं यद्भूतं यच्च भाव्यम् उतामृतत्वस्येषा नो जदन्नेनादिरोहति ॐ एतावानस्य महिमादो ज्यायांश्च भूरुघः पादोऽस्य विश्वा भूतानि त्रिपादस्य मृतं दिवि ॐ त्रिपादूर्ध्व उदैत्पुरुहः पादोऽस्येहाभवत्पुनः ततो विख्वं व्यक्रामत्साशन नशने अभि ॐ ततो विराड जायत विराजो अधि पुरुहः सजातो अत्यरिच्यत पश्चाद्भूमिमथो पुरः ॐ तस्माद्यज्ञात् सर्वभूतः संभृतं बृहदाज्यम् पशूंस्तांश्चक्रे वायव्या नारण्या ग्राम्याश्च ये ॐ तस्माद्यज्ञात् सर्वभूतानि च सामानि यज्ञिरे छन्दाग्गुंसि यज्ञिरे तस्माद्यजुस्तस्मादजायत ॐ तस्मादश्वा अजायन्त जेके चोभयादतः गावो हयज्ञिरे तस्मात्तस्माज्जाता अजावयः ॐ तं यज्ञं वरिः क्षिप्रौक्षन् पुरुघं जातमग्रतः तेन देवा अजयन्त साध्या ऋघयश्च जे ॐ यत्पुरुघं व्यदधुः कतिधाभ्यकल्पयन्न मुखङ्गिमस्यासीत् किं बाहु किमुरुपदा उच्येते ॐ ब्राह्मणोऽस्य मुखमासीद्बाहु राजन्यः कृतः ऊरुदस्य यद्वैश्यः पद्व्यागुं शूद्रो अजायत ॐ चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखा दग्निरजायत ॐ नाभ्या आदिदन्तरिक्षगुं शीर्ष्णोद्यौहौ समवर्तत पद्भ्यां भूमिर्दिशः श्रोत्रात्तथा लोकान् अकल्पयन् न ॐ यत्पुरुघेण हविघा देवा यज्ञमदन्वद वसन्तोऽस्यासीदाज्यं ग्रीष्म इद्मः शरद्भवीः ॐ सप्तास्यासन् परिधयस्त्रिः सप्तसमिधः कृताः
यद् यज्यन्तन्वाना अवधनन् उरुखं पशुं मा ॐ यज्येन यज्यमयजन्त देवास्तानि धर्माणि प्रथमान्या सन्न देहनागं महिमानः सजन्तयद्रभूर्भे साध्याः सन्ति देवाः अथ उत्तरनारायणसूक्तम् ॐ अध्व्याः संभृताः पृथिव्यैरथाज्जभिष्वकर्मणः समवर्ततग्रे तस्य त्वष्टाभिदधद्रूपमेति तन्मर्द्यस्य देवद्वमाजानमग्रे ॐ भेदाहमेदं पुरुषं महान्त मादिद्यवर्णं तमसः परस्तात् तमेव विदित्वादिमृत्युमेदि नान्यः पन्था विद्यते यनाय ॐ प्रजापतिश्चरदि गर्भे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा स्तस्मिन्हदस्दुर्भुवनानि विश्वा ॐ यो देवेभ्य आदपदिजो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्राह्मये ॐ रुचं ब्राह्मं जनयन्तो देवा अग्रे दादब्रुवन्न जस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा अशन्वशे ॐ श्रीश्च ते लक्ष्मीश्च पत्न्या बहोरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तं इषणन्निघाणामुम्म इखाण सर्वलोकम्म इखाण रुद्रे द्वितीयोऽध्यायः हरिः ॐ।